भयंकरं नारायणं सपृष्टो सदाशिवं विदातं अनन्तनामाद्यं यतो सदा त्रयमाणपदि अभयं प्राप्तमिष्टेन निर्वयं देहि अनन्तनाम नागेशो कृष्णशापादपसनां रक्षाताग्निसम्प्राप्त्यां स्वभयं ये ददातनः अनन्तनाम नागेशो विश्वरूपो भयङ्करं नारायणेन संपृष्टो सदाशिवं विदातनः ॐ नमस्ते सुसर्वेभ्यो एके च ये पृथिवी मनो ये अन्तरिक्षेभ्यां सर्वेभ्यो नमो नमः अष्टगुणनागदेवताय नमः नवगुणनागदेवताय नमः अनन्तनागेशो कृष्णशापादप्रश्नां रक्षाताक्षरे सम्प्राप्त सौभयं ये ददातनः अनन्तनागेशो विश्वरूपो भयङ्करः नारायणेन संपृष्टो सदाशिवं विदातनः अनन्तनागेयं ज्ञातो सैव महाबली अभयं प्राप्त कृष्णेन स्वनंदसो साक्षात् निर्भयं कुर्मा सदा अनेन भोजनेन प्रीतो सुखं करो वै परिप्राप्यां सुखी अभियासनं मे प्रयच्छन्तो कालसर्वसदोषोऽहं सान्तोपं सर्वदा तृप्तो नागप्रक्षमे धनदानसम्पदां जले विहरत्वं नाग गङ्गैः शान्तिवदो यावः अनन्तनागेशो कृष्णस्य पादप्रश्नां रक्षाताक्षेण सम्प्राप्तं शोभं हि ददातनः अनन्तनागेशो विश्वरूपो भयङ्करः नारायणं संपृष्टो सदाशिवं विदातनः नमस्ते सर्वेभ्यः एके च ये प्रेमनो ये तृतीभ्यां सर्वेभ्यो नमः अष्टगुणनागदेवताय नमः नवगुणनागदेवताय नमः अनन्तनागेशो कृष्णशापादप्रश्नां रक्षाताक्षेण सम्प्राप्तः सोऽयं ये ददातनः अनन्तनागेशो विश्वरूपो भयङ्करः नारायणं संपृष्टो सदाशिवं विदातनः